ॐ नमो भगवते रुद्राय। नमस्ते रुद्रमन्यव उतो दहिषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः। या तयुषः शिवतमा शिवम् बभूवते धनुः। शिवा शरव्या जातपतया नो रुद्रमृडया। या ते रुद्र शिवा तनूरघोरा पापकाशिनी। तया नस्तनुवाशन्तमया गिरिशन्ताभिजाकशीः। यामिषम् गिरिशन्तहस्ते विभक्ष्यस्तवे। शिवाङ्गिरित्रताम् कुरु माहि पुंसेः पुरुषम् जगत्। शिवेन वचसा त्वा गिरिशाच्छा वदामसि। यथा नः सर्वमिज्जगत यक्ष्मगुम् सुमना असत्। अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक्। अधीकश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः। असौ यस्ताम्रो अरुण उत बभ्रः सुमङ्गलः। ये चेमागुम् रुद्र अभितो दिक्षु श्रुताः सहस्रसो मीशागुम् हेडगीमहे। असौ यो वसर्पति नीलग्रीवो विलोहितः। उतैनम् गोप अदृशन्नदृशन्नुतहार्यः। उतैनम् विश्वभूतानि स दृष्टो मृडयादिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेधुभे। अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्त्वमुभयोराग्नियोज्या।